अभिवादये अहमस्मि सुनील जोशी अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः अद्यतः अमेरिकायां परमाणु सुरक्षा शिखर सम्मेलनं समारभते अस्य उद्देश्यं परमाणु आतंकवाद संकटतः विश्वस्य सुरक्षार्थं कार्याचरणं विद्यते अस्मिन् शिखर सम्मेलने 50 अधिक देशानां नेतारः परमाणु आतंक विषये परिचर्चिष्यन्ति तत्र हि विश्वनेतारः परमाणु अस्त्राणाम् आतंकी गुल्मेभ्यः उपलब्धता निराकरण विषये योजनां निर्मास्यन्ति इदं आमान्यते यत् समस्तेऽपि विश्वे 18,000 मेट्रिक टन मितं यूरेनियम प्लूटोनियम इति रेडियोधर्मी तत्त्वद्वयम् उपलब्धमस्ति यस्य दुरुपयोगः आतंकेभिः कर्तुं प्रयत्यते वॉशिंग्टने परमाणु सुरक्षा सम्मेलनात् पूर्वं आयोजिते रात्रिभोजे भागं भजितुं प्रधानमंत्री श्री नरेन्द्र मोदी व्हाइट हाउस इत्यत्र सम्प्राप्तः यत्र तस्य स्वागत सत्कारः तत्र तेन प्रमुखाधिकारिणा कृतः रात्रिभोजेऽस्मिन् सहभागं कर्तुं विश्वस्य शीर्षनेतारोऽपि तत्र सम्प्राप्ताः सन्ति अस्य रात्रिभोजसमारोहस्य आयोजनम् अमेरिकीयो राष्ट्रपतिः बराक ओबामा कुरुते भारतामेरिकयोः मध्ये लेजर इंटरफेरोमीटर ग्रेविटेशनल वेव ऑब्जर्वेटरी लीगो इति परियोजनायाः सन्धिः सञ्जातः अतः प्राक् प्रधानमंत्री श्री नरेन्द्र मोदी भारतीय अमेरिकीय समुदायेन साकं संभाषितवान् प्रधानमंत्रिणा न्यूजीलैंड प्रधानमंत्रिणा जॉन की इत्यनेन साकमपि मंत्रणा कृता केन्द्रीय उर्वरक रसायन मंत्री अनंत कुमारः प्रावोचत् यत् ऐषमो वर्षे यूरिया उर्वरकस्य 45 उत्तर 200 लक्ष मैट्रिक टन मितं उल्लेख्यम् उत्पादनं जातम् अमुना प्रोदितं यत् उत्पादनं वर्धते केंद्र प्रशासनस्य नूतन यूरिया नीतेः महत्वपूर्णं योगदानं वरीवर्तते संप्रति द्रुतवार्ताः राष्ट्रीय सुरक्षा सम्मर्शदेन अजित डोभालवर्येण अमेरिकीय समकक्षेण सुसान रायसेन समं सम्भाषणं विहितम् डोभालेन अत्रावसरे प्रक्षेपास्त्र प्रौद्योगिकी नियन्त्रण व्यवस्थायां भारतस्य सदस्यता समर्थनं साम्रेडमुक्तम् वित्तमन्त्रिणा अरुण जेटलिना आस्ट्रेलिया प्रधानमन्त्रिणा मेल्कम टर्नबुलेन साकं सम्भाषणं कृतं केन्बरायाम् उपवेशनावसरे टर्नबुलेन भारतेन सह नवीकरणीयोर्जा क्षेत्रे सहयोगस्य अभिरुचिः प्रकटिता कोलकातायाम् एकस्य निर्माणाधीन सेतोः पतनकारणेन 29 मृताः 37 आहताः सेतोः ध्वंसावशेषेषु भूरिजनाः विमर्दिताः सन्ति इति आशङ्क्यते समस्तेऽपि देशे विद्युदापूर्तेः विवरणं दूरभाषमाध्यमेन जनजनेषु सम्प्रापयितुं केन्द्रीय विद्युन्मन्त्रालयेन एकं नूतनं दूरभाषीय एप् इति तन्त्रं समारब्धम् एतच्च नवदिल्ल्याम् ऊर्जामन्त्री पीयूष गोयलः सम्पादितवान् अद्यारभ्य पीपीएफ एनपीएस सुकन्या समृद्धि कृषक विकास पत्रादि योजनासु कुशिद नैयून्यं भविष्यति कारयानानि च तत्तत् कारणैः महार्घतां प्राप्स्यन्ति सर्वोच्च न्यायालयेन दिल्ली राजधानी क्षेत्रे डीजल इंधन चालित टैक्सी कैब यानानां सीएनजी इंधने परिवर्तनार्थं मासावधिकः समयः कल्पितः टैक्सी चालकैः एतदर्थं याचिका प्रस्तुता आसीत् हंगरी देशस्य इम्रे कोर्टेसः इत्याख्य नोबेल साहित्य पुरस्कार विजेता सुदीर्घ रोगेण निधनम् उपगतः असौ 66 वर्षीयः अवर्तत प्रधानमन्त्रिणा बेल्जियम यात्रावसरे तत्रत्यैः प्राच्यविद्याविशारदैः सह सम्भाषणं कृतम् इमे प्राच्यविद्यानुसन्धानपराः भारतीय ज्ञानपरम्परां विश्वमञ्चे उपस्थापयन्तः सन्ति तुर्कीदेशस्य दक्षिणपूर्वीय दियार बाकिर क्षेत्रे गुरुवासरे बसयानस्थात्रं निकषा दुरापन्न विस्फोटे न्यूनान्यूनं 7 आरक्षिभटाः मृताः 27 जनाश्च व्रणीभूताः विंशति क्रिकेट विश्वचषक स्पर्धातः भारतं बहिर्भूतं ह्यः समायोजिते उपान्त्यचक्रे वेस्टइंडीज दलेन भारतं पराभूतम् वार्ता संस्करणम् एतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्